अस्तु, प्रारम्भं करोतु महोदये। अस्तु महोदय। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। एनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। धन्यवादाः। अद्य समासः इति विषयस्य परिचयं कुर्मः। तत्र संस्कृतभाषायाम् अत्यन्तं प्रमुखः विषयः समासः। दीर्घपदानां योजनेन भाषा सौन्दर्यं वर्धते इति चिन्तयित्वा कवयः सुन्दरतया समासपदानां योजनं सर्वत्र कृतवन्तः। अस्मिन् स्तरे वयं समासानां परिचयं कुर्मः, कथं समासं करणीयम् इति विषयं पश्यामः, पठामः च। इदानीं समासस्य लक्षणं किम्? समासः इत्युक्ते कः अर्थः? कोऽपि वक्तुम् इच्छति वा? समस्यते अनेन इति समासः। समस्यते, समस्यते इत्युक्ते किम्? अनेकपदानाम् एकत्रीभवनम्। अनेकपदानाम् एकपदीभवनम् इत्युक्ते बहूनां पदानां योजनम् एकत्र इत्युक्ते अनेकस्य पदस्य एकत्र योजनं, संक्षिप्तीकरणम् इति वक्तुं शक्यते। इदानीं रामः लक्ष्मणः च वनं गच्छतः, अत्र कति पदानि सन्ति? रामः लक्ष्मणः च वनं गच्छतः, पञ्च पदानि सन्ति। तत्र पदम् इत्युक्ते किम् इति वयं जानीमः, सुबन्तं तिङन्तम् इति पदम्। सुबन्तम् इत्युक्ते नामपदम्, तिङन्तम् इत्युक्ते क्रियापदम्। इदानीं वयं चिन्तयामः, अहो अव्ययं च इत्युक्ते अव्ययं किल, तत् कथं नामपदम् इति भविष्यति इत्युक्ते क्रियापदान् विहाय अन्यत् सर्वं नामपदम् इत्येव वयं अत्र चिन्तयामः। अस्तु, इदानीं रामः लक्ष्मणः च वनं गच्छतः, तत्र समासं क्रियते चेत् कथं भविष्यति? कोऽपि वक्तुम् इच्छति वा? रामलक्ष्मणौ वनं गच्छतः। तत्र किमभवत्?
रामलक्ष्मणौ वनं गच्छतः। तत्र रामलक्ष्मणौ इति द्विवचनम् आगतम्, अतः च इति अव्ययस्यापि निष्कासनं कृतवन्तः। अन्यदेकम् उदाहरणं पश्यामः। कालिदासेन विरचितं काव्यं सर्वैः पठनीयं। तत्र कथं कर्तुं शक्यते, समासं क्रियते चेत्? क्रमेण गच्छामः, क्रमेण गच्छामः इत्युक्ते आल्फबेटिकल् आर्डर् मध्ये वदन्तु, तदा अधिककोलाहलः न भवति। वदन्तु। कालिदासविरचितं कालिदासविरचितं काव्यं सर्वैः पठनीयम्। तदनन्तरम् अन्यदेकम् उदाहरणं पश्यामः। वीराः पुरुषाः देशस्य रक्षणाय युध्यन्ते। तत्र कथं कर्तुं शक्नुमः? महोदय एकवारं पुनः पृच्छतु। वीराः पुरुषाः देशस्य रक्षणाय युध्यन्ते। वीरपुरुषाः देशस्य रक्षणाय युध्यन्ते। देशरक्षणाय तदेव, वीरपुरुषाः देशरक्षणाय युध्यन्ते। इदानीं तत्र कति पदानि आसन्? वीराः पुरुषाः देशस्य रक्षणाय युध्यन्ते इति पञ्चपदानि आसन्। वयं इदानीम् अत्र समासस्य प्रयोगानन्तरं कति पदानि सन्ति? त्रीणि पदानि। अग्रे, कृष्णस्य समीपं गावः चरन्ति, अथवा अहं कृष्णस्य समीपं गच्छामि। तत्समये दिलीप् महोदय। आम्, कृष्णस्य समीपम् अहं गच्छामि, अथवा गावः समीपे गच्छामि, अहं कृष्णसमीपे गच्छामि। तदेव, तत्र किं भवति इत्युक्ते समीपम् इत्यर्थे उप इति पदं योजयामः, तदा किं भवति? उपकृष्णं गावः चरन्ति। उपकृष्णम्, अहम् उपकृष्णं गच्छामि, अहं कृष्णस्य समीपं गच्छामि इत्यर्थः एव उपकृष्णम् इति। अग्रे, वाल्मीकिः तपसि स्वाध्याये च निरतं नारदं पृष्टवान्। पुनः एकवारं वदामि। वाल्मीकिः तपसि स्वाध्याये च निरतं नारदं पृष्टवान्। तदा धनश्री महोदय। अहं वा? आम्। वाल्मीकिः तपसा स्वरचितं नारदं पृष्टवान्, एवं वा? एकनिमिषं तत्र पश्यन्तु। वाल्मीकिः तद् तथा एव भवति, तपस्वाध्यायनिरतम्। अत्र टङ्कणदोषः अस्ति, तपस्वाध्याय महोदय न दृश्यते, किमपि न दृश्यते।
न दृश्यते वा अहो इदानीं दृश्यते वा न न प्रथम प्रेजेंटेशन मोड अद्यपि न दृश्यते एवं वा एकनिमिषम् एकनिमिषं स्थगितम् हा वाल्मीकिः तपसि स्वाध्याये च निरतं नारदं पृष्टवान् तत्र किं भवति वाल्मीकिः तपस्वाध्यायनिरतं नारदं पृष्टवान् अवगतं वा पुनरेकवारम् अहम् अत्र दृश्यते तत्र इदानीं सम्यक् दृश्यते वा दृश्यते अग्रे तत्र समासः तत्र किम् इत्युक्ते केचन पारिभाषिकपदानि सन्ति ते के इति कोऽपि वक्तुम् इच्छति वा पारिभाषिकपदानि तत्र पूर्वपदम् उत्तरपदम् समस्तपदम् सम्यक् सर्वे सम्यक् जानन्ति समस्तपदम् उत्तरपदम् तदनन्तरं विग्रहवाक्यम् अस्तु इदानीं तत्र समस्तपदम् इत्युक्ते बहूनां पदानां योजनेन एकपदं यद् आयाति तत् समस्तपदम् इति कथ्यन्ते तत्र उदाहरणार्थं सीतापतिः इत्यस्ति तत्र सीतायाः पतिः सीतापतिः श्रीरामः इति वयं जानीमः सीतायाः पतिः इति न वदामः सीतापतिः इति वदामः तद् समस्तपदम् इति कथ्यन्ते तदनन्तरम् अन्य उदाहरणानि इत्युक्ते उपकृष्णं कृष्णस्य समीपम् उपकृष्णम् पुस्तकहस्तः तस्य अग्रे पश्यामः पुस्तकं हस्ते यस्य सः रामलक्ष्मणभरतशत्रुघ्नाः तत्र रामः लक्ष्मणः च भरतः च शत्रुघ्नः च इति तत्र रामलक्ष्मणभरतशत्रुघ्नाः इति समस्तपदम् इति वदामः पूर्वपदम् इत्युक्ते किम् पूर्वपदं पूर्वं श्रूयमाणं पदम् इति पूर्वपदं तदेव तत्र सीतापतिः इति वदामः किल तत्र सीता इति प्रथमं पदं यत् श्रूयते तत् पूर्वपदम् तदनन्तरं
उपकृष्णं कृष्णस्य समीपम् इति वदामः किल, तत्र उप इति पदं पूर्वपदं पुस्तकहस्तः, तत्र पुस्तक पुस्तक, तदनन्तरं रामलक्ष्मणभरतशत्रुघ्नाः इत्यत्र राम एव पूर्वपदमस्ति, शत्रुघ्नः इति उत्तरपदम्। उत्तरपदम् इत्युक्ते समासस्य अन्तिमः भागः यदस्ति तत्, तत्र सीतापतिः इत्यत्र पतिः, उपकृष्णम् इत्यत्र कृष्ण, पुस्तकहस्तः इत्यत्र हस्तः एवम्। अग्रे विग्रहवाक्यम् इत्युक्ते किम्? तत्र स्पष्टीकरणार्थम् अर्थस्य स्पष्टीकरणार्थं तथा च पदानां सम्बन्ध दर्शति इत्युक्ते समासस्य अर्थं बोधयितुं यद् वाक्यं प्रयुज्यते सम्यक् सम्यक्, समासस्य अर्थं बोधयितुं यद् वाक्यम् उच्यते तदेव विग्रहवाक्यम् इत्युक्ते एक्स्पेन्शन्। तत्र उदाहरणार्थं वृक्षमूलम् इत्यस्ति, तत्र तस्य विवरणं यत् दीयते तत् इदानीम् उपकृष्णम् इति उक्तं किल, तत्र कृष्णस्य समीपम् तद् विग्रहवाक्यं भविष्यति। तदनन्तरं पुस्तकं हस्ते यस्य सः, पुस्तकहस्तः यस्य हस्ते पुस्तकम् अस्ति इत्यर्थः। रामः च लक्ष्मणः च भरतः च शत्रुघ्नः च इति विग्रहवाक्यम्। इदानीम् अभ्यासं कुर्मः, क्रमेण गच्छामः। समस्तपदं वक्तव्यं, सूर्यस्य दर्शनं, तत्र दीप्ति महोदय सूर्यदर्शनं, सम्यक्, देवक्याः देवक्याः नन्दनः, मञ्जरी डाक्टर् मञ्जरी महोदय शब्द न दृश्यते, विग्रहवाक्यं न दृश्यते, देवक्याः नन्दनः, देवकी नन्दनं, देवकी नन्दनः। अग्रे कृष्ण एकनिमिषं, कृष्णं फलकं, हर्षदा महोदय कृष्णफलकं, कृष्णफलकं, अग्रे बहूनि फलानि यस्मिन् सः इत्युक्ते तत्र वृक्षः, वृक्षस्य विषये बहूनि फलानि यस्मिन् वृक्षे अस्ति इत्यर्थः। हेमा महोदय हेमा महोदय न श्रूयते, बहुफलः संस्कृतस्य सेवा, तत्र माधुरी महोदय संस्कृतसेवा, संस्कृतसेवा, भारतम् इति देशः, मनीषा महोदय भारतदेशः, भारतदेशः, सम्यक्। अग्रे इदानीं समस्तपदं दत्तमस्ति, विग्रहवाक्यं वक्तव्यं, कुन्तीपुत्रः शारदा महोदय, अहं
कौन्तेयः न न तत्तु अत्र समासस्य अभ्यासः कुन्त्यायाः कुन्त्याः पुत्रः कुन्त्याः पुत्रः कुन्ती कुन्त्याः पुत्रः अवगतं वा अग्रे पशुपतिः सुकन्या महोदय पशूनां पतिः पशुपति नीलमेघः शंकरी महोदय नीलः च मेघः च नीलः मेघः अग्रे कृष्णार्जुनौ विठ्ठल महोदय कृष्णः च अर्जुनः च कृष्णः च अर्जुनः च अधीतशास्त्रः शरद जोशी महोदय महोदय शास्त्रम् अधीतं येन सह अधीतं शास्त्रं येन सह अग्रे महाकविः उषा पाटील महोदय महान कविः महान कविः सम्यक् अग्रे चोरभयम् चोरात् भयम् कार्यकुशलः भाग्य महोदय कार्ये कुशलः सम्यक् अग्रे वृक्षमूलम् धनश्री महोदय वृक्षस्य मूलम् अग्रे तपः एव धनः दिलीप महोदय क्षम्यताम् अहमेव अस्तु तपोधनं तपः एव धनम् अग्रे गदापाणिः दिलीप महोदय गदापाणिः दिलीप महोदय गदायाः यस्य हस्ते गदा अस्ति इति तस्य विग्रहवाक्यं कथं वदामः यस्य हस्ते गदा अस्ति न न तथा एव तथा नास्ति तस्य अर्थमेव मया उक्तं किन्तु विग्रहवाक्यं कथं करणीयं तत्र पाणौ यस्मिन् गदा पाणौ यस्य सः यस्य हस्ते गदा अस्ति गदा पाणौ पाणिः तत्र यस्य गदा पाणौ यस्य सः गदा पाणिः भीमः इति वक्तुं शक्नुमः अत्र एकः प्रश्नः आधिक्येन एकवचने एव पाणि इति भवति वा तत्सर्वम् अग्रे पश्यामः ओ अस्तु एतेषु के समासाः के न इति वक्तव्यम् प्रथमं देवालयः समासशब्दः वा समासपदं वा दीप्ति महोदय देवालयः समासः देवालयः समासः अस्तु अग्रे सर्वशर्वः इत्यस्ति तत्र समासः अस्ति वा तत्र अस्ति तथा नास्ति तत् किमर्थम् इति अग्रे पश्यामः मम आशा तत्र हर्षदा महोदय न सन्धि अस्ति तत्र सन्धिः अस्ति पित्राज्ञा तत्र
हेमा महोदय समासः अस्ति अस्तु जलेस्मिन् मनीषा महोदय नास्ति संधि अस्ति संधिः अस्ति अग्रे एकैकम् माधुरी महोदय समासः अस्ति समासः अस्ति इदानीं तस्य कारणं वक्तुं शक्यते वा यत्र समासः अस्ति इति उक्तं यत्र न इति उक्तं तस्य कारणं किम् इति वक्तुम् इच्छन्ति वा यत्र समासः अस्ति तत्र द्वौ शब्दाः सन्ति शब्दयोः मध्ये सम्बन्धः आवश्यकं यत्र यत्र समासः अस्ति तत्र प्रथम पूर्वपदं प्रातिपदिकम् अस्ति तदेव सामान्य नियमः अस्ति तत्र खण्डद्वयं भवति किल प्रथमखण्डे विभक्तिः न श्रूयते तत्समये तत्र समासः अस्ति इति वक्तुं शक्नुमः एतत् सामान्यनियमः कदा कदा तत्र अन्य विषयः अपि आगच्छति तदग्रे पश्यामः इदानीं देवालयः इत्यस्ति किल तत्र देव इति प्रातिपदिकम् अतः देवालयः इति तत्र समासः पुनः सर्वशर्वः इत्यत्र सर्वः शर्वः इति पदद्वयमस्ति तत्र सर्वः इति प्रातिपदिकं नास्ति अस्ति विभक्तिः अस्ति तत्र सर्वः इति तत्कारणात् तत्र समासः नास्ति इति वदामः तदनन्तरं मम शर्वः इति कः अर्थः शर्वः शर्वः इत्युक्ते मङ्गलकरः इत्यर्थः तत्र शर्मा इति अपि बहवः बहूनां नाम अस्ति किल शर्मा शर्वा शर्मा एतत् सर्वं मङ्गलकरम् इत्यर्थः अस्तु ममाशा इत्यत्र किमर्थं तत्र समासः नास्ति मम आशा मम इति षष्ठ्यां विभक्त्याम् अस्ति मम शब्दः अस्मत् शब्दस्य षष्ठी विभक्ति अतः तत्र प्रातिपदिकम् इति नास्ति अतः तत्र सन्धिः एव मम आशा अग्रे पित्राज्ञा तत्र पितृ इति प्रातिपदिकम् अस्ति अतः पित्राज्ञा ऋकारान्त पितृशब्दः जलेस्मिन् तत्र सप्तमी विभक्तिः जले जले इति जलशब्दस्य सप्तमी विभक्तिः एकवचनम् अस्ति अतः तत्रापि समासः नास्ति पुनः एकैकं तत्र एकम् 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 एक एकम् तत्र एक इति प्रातिपदिकम् एकः एका एकम् इति वक्तुं शक्यते किल तत्र अतः तत्र समासः एक एक एकम् एकैकम् इति समासः अग्रे पश्यामः समासः वा सन्धिः वा इदानीं वयं देवालयः इति सवर्णदीर्घसन्धिः इत्यपि पठितवन्तः किल तत्र देवालयः इत्यत्र देव आलयः इत्यपि वक्तुं शक्यते देवस्य आलयः इत्यपि वक्तुं शक्यते द्वयम् अपि
सवर्ण दीर्घ संधि एव। तदनन्तरं पित्राज्ञा इत्यस्ति, पितुराज्ञा इत्यपि अस्ति। कः भेदः? प्रथमं समस्तपदं द्वितीयं सन्धि अस्ति। तदेव तत्र किं भवति इत्युक्ते पित्राज्ञा इत्यत्र पितृ ऋकारान्तशब्दस्य पितृशब्दः अस्ति, तस्य प्रातिपदिकं पित्राज्ञा इत्यत्र। पितुराज्ञा इत्यत्र पितुः इति षष्ठी विभक्ति, षष्ठी विभक्ति, अतः तत्र सन्धिः एव। प्रथम उदाहरणे देवालयः कथं देवालयस्य प्रसालयः भवति सवर्णदीर्घसन्धि? देवालयः किन्तु आन् द रैट् सैड् देवालयः देवस्य प्लस् आलयः इति तथापि वक्तुं शक्यते इत्येव। देवस्य आलयः अपि देवालयः एव इति दर्शयितुमेव देवस्य आलयः इत्यत्र समासः अस्ति वा? देवस्य आलयः देवस्यालयः न भवति, किं देवस्यालयः भवेत्? तत्र टङ्कणदोषः अस्ति इति मन्ये। प्रथमे पितुः आज्ञा इव पितुरज्ञा, तदेव देवस्यालयः इति भवेत्। तदेव अस्तु। मनोहरः तत्र मनस् इति प्रातिपदिकम् अस्ति। मनोहरः तस्य मनसः हरः इत्युक्ते मनसोहरः इति भविष्यति सन्धि। मनसः हरः इत्युक्ते मनसोहरः। अग्रे तत्र प्रथमखण्डे विभक्तिः न श्रूयते। अत्र देवालयः देव आलयः पित्राज्ञा मनोहरः इत्यत्र केवलं प्रथम पूर्वपदस्य प्रातिपदिकमेव द्रष्टुं शक्नुमः। तत्र समासः अस्ति इति वदामः। तत्र द्वितीयखण्डे देवस्य पितुः मनसः इति तत्र सन्धिः सन्धिकार्यः कार्यस्य सन्धिकार्यः भवति, तत्र समासं कर्तुं न शक्यते। अग्रे अहं देवस्य आलयं गच्छामि, अहम् आलयं देवस्य गच्छामि, गच्छामि आलयम् अहं देवस्य। तदनन्तरं देवस्य अहं गच्छामि आलयम्, एतत् सर्वं साधुप्रयोगः एव, किन्तु अहं देवालयं गच्छामि इत्यत्र एव समासः भवति। अहम् आलयदेवं गच्छामि इति वदामि चेत् तदा तत्र समासस्य अवकाशः नास्ति। अहं देव आलयं गच्छामि इति देवालयस्य खण्डनं कृत्वा वदामि चेत् तदपि अशुद्धप्रयोगः। देव अहं गच्छामि आलयम् इति वदामि चेत् तदपि अशुद्धप्रयोगः। तत्र एकं श्लोक अन्यदेकम् उदाहरणमस्ति। तत्र राज्ञः पुत्रः आगच्छति, तत्र राजपुत्रः आगच्छति इति वक्तुं शक्यते। यदि अहं वदामि
भवति दर्शनम् राज्ञः पुत्रः चोरस्य धावति तत्र राजपुत्रः इति वक्तुं तत्र पदानां योजनं सम्यक् न भविष्यति अवगतं वा अत्र वाक्यद्वयम् आगतं भवति दर्शनं राज्ञः इत्युक्ते राज्ञः दर्शनं भवति पुत्रः चोरस्य चोरस्य पुत्रः धावति इति राजपुत्रस्य वयं तत्र भिन्नवाक्येषु तेषां प्रयोगं कुर्मः चेत् तत्र समासस्य अवकाशः एव नास्ति अस्तु इदानीं संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु विवक्षाम् अपेक्षते इति एकं श्लोकम् अस्ति तत्र संहिता एकपदे नित्या धातु उपसर्गयोः अपि नित्या समासे अपि नित्या वाक्ये विवक्षया कर्तुं शक्यते इत्यर्थः तत् किं वदति संहिता इत्युक्ते पदानां सामीप्यम् तत्र संहितैकपदे नित्या इत्यत्र एकपदे यदि एकं पदमस्ति चेत् तत्र सन्धिः करणीयः एव उदाहरणार्थं राम इत्यस्ति किल राम इति प्रातिपदिकम् अस्ति तत्र रामौ इति वदामः किल राम सुऔ तत्र द्विवचनं रामपदस्य द्विवचनं वदामः किल तत्र औ इति प्रत्ययः आगच्छति तत्समये वयं राम औ इति न वदामः रामौ इति तत्र संहिता सन्धिः करणीयः तदनन्तरं धातु उपसर्गयोः मध्ये अपि सन्धिः करणीयः तत्र उदाहरणार्थं प्र इति उपसर्गः एति इति अस्ति तत्रापि प्रे इति आगच्छति किल तत्रापि सन्धिः करणीयः एव तदनन्तरं समासे कथं भवति नीलम् उत्पलम् इत्यस्ति चेत् नीलोत्पलम् इत्येव वदामः तदनन्तरं वाक्ये तु अस्माकम् इच्छानुसारं वक्तुं शक्यते अवगतं वा अग्रे तत्र एकपदी भवनं समासः इति वयं जानीमः तत्र केचन विषयाः सन्ति पृथक् लेखनं दोषः इत्युक्ते वयं देवालयः इत्यत्र इदानीं दृष्टवन्तः किल अहं आलयं देव गच्छामि इति वक्तुं न शक्यते तस्य देवालयपदस्य पृथक्करणं न शक्यं तदनन्तरं क्रमः निश्चितः तत्र तस्य क्रमपरिवर्तनं न करणीयम् मध्ये अन्येषां पदानां योजनं न करणीयं तदेव अर्थः पृथक्करणं अशक्यम् इति उक्तं किल तदेव देव अहम् आलयम् इति न भवति समस्तपदात् एकः एव विभक्तिप्रत्ययः भवति तत्र किं भवति इत्युक्ते समासः
सुबन्ताना अधिकतया सुबन्तानाम् एव भवति तिङन्तानां केचन उदाहरणानि एव विशेष स्थले एव द्रष्टुं शक्नुमः तत्र पूर्वपदस्य विभक्तिः न भवति अन्त्ये एव विभक्तिः द्रष्टुं शक्यते संधिः क्रियते चेत् एकपदी भवनं न शक्यम् अवगतं वा समासः क्रियते चेत् एव वस्तुद्वयं योजितं भवति अवगतं वा अग्रे अन्तिमद्वये पुनरेकवारं तत्र तद्वयं तद्वयं वस्तुद्वयं तत्र सन्धिः क्रियते चेत् एकपदीभवनं कर्तुम् एकपदीभवनम् इति वक्तुं न शक्यते इदानीं वयं दृष्टवन्तः किल सर्वः शर्वः सर्वः शर्वः तत्र सन्धिः भवितुमेव न शक्यते क्षम्यतां समासः भवितुमेव न शक्यते समासः क्रियते चेत् एव वस्तुद्वयं योजितं भवति वस्तुद्वयस्य योजनेन एव समासः इति द्रष्टुम् इति वक्तुं शक्यते अवगतं वा इदानीं देवस्य आलयः इत्यत्र षष्ठी तत्पुरुष समासः इति वक्तुं शक्यते वा इत्युक्ते तत्र देवस्य आलयं गच्छामि इति वक्तुं शक्यते देवालयं गच्छामि इत्यपि इच्छानुगुणं वक्तुं शक्यते तत्र देवालयम् अहं गच्छामि गच्छामि अहं देवालयम् इत्यपि वक्तुं शक्यते किन्तु देवालयशब्दे अन्यपदानां योजनं न करणीयम् अग्रे अव्ययं कथं सुबन्तम् इत्युक्ते तद् पूर्वमेव मया उक्तं तत्र क्रियापदं विहाय किं भवति इत्युक्ते अव्ययं तत्र सुप् प्रत्ययस्य योजनेन तस्य अस्माकम् इच्छानुसारं तस्य प्रयोगं कर्तुं शक्यते अतः अव्ययमपि अत्र सुबन्तमेव इति वयं पश्यामः तत्र समसनम् समासः इत्युक्ते तत्र सम् उपसर्गपूर्वक अस् धातुः तत्र घञ् इति प्रत्ययः आगच्छति तदा समासः इति भविष्यति इदानीं पुस्तकहस्तः तत्र त्रिषु लिङ्गेषु अपि भवितुं शक्यते वा इति प्रश्नः पृच्छन्ति जनाः छात्राः तत्र त्रिषु लिङ्गेषु अपि तस्य प्रयोगं कर्तुं शक्यते इदानीं समासः विकल्पेन कर्तुं शक्यते किन्तु सन्धिः निश्चयेन भवति यदि समासः कृतः महोदय त्रिषु लिङ्गेषु भवितुं शक्यते इति प्रातिपदिकं लभ्यते वा समस्तपदं तत्र पुस्तकहस्तः तत्र वदतु यदि पुस्तकहस्तं
तस्य कथं विग्रहवाक्यं वदतु. पुस्तके पुस्तकं हस्ते यस्य सः वा यस्याः सः सा और यत् यस्य तत् ततः अहम् अवगच्छामि. मम प्रश्नः अस्ति विग्रहवाक्यं यदा समस्तपदं भवति तत् समस्तपदं प्रातिपदिकं वा न वो बिकास् विग्रहवाक्यम् इस् मेड् आफ् यस्य. ओके ओके पुस्तकं हस्ते यस्याः सा पुस्तकहस्ता इति स्त्रीलिङ्गे भवति किल सरस्वती. तत्र केषुचित् समासेषु लिङ्गं निश्चितं भवति, केषुचित् समासेषु लिङ्गत्रयं कर्तुं शक्यते इति तत्र तस्य सम्यक् ज्ञातव्यं. सर्वत्र सर्वस्य सर्वेषु उपयोगं कर्तुं न शक्यते, तत्र नियमः अस्ति, तत् नियमं पालयित्वा. रामलक्ष्मणौ इति केवलं पुल्लिङ्गे अस्ति. हा तत्र हा रामलक्ष्मणौ तत्र तस्य स्त्रीलिङ्गे कर्तुं न शक्यते. न शक्यते रामः सीता च इति तत्र रामसीते इति आगच्छति. हा तदे अत्र अन्य प्रश्नाः सन्ति वा महोदय? इषु लिङ्गेषु तत्र उपयोजनं पुस्तकं हस्तं यदि क्रियते तत् पुस्तकं हस्ते यस्य तत् इति भवति. किन्तु तस्य प्रयोगः व्यवहारे अस्ति वा? अस्ति वा व्यवहारे? इदानीं व्यवहारे पुस्तकहस्तं मित्रं मित्रम् तथा वक्तुं शक्यते. पुस्तकहस्ता छात्रा तथा पुस्तकहस्तः मनुष्यः इत्युक्ते वक्तुं शक्यते. कलत्रमपि अस्ति. तदेव अवगतं वा? प्रश्नः महोदय, सन्धि द्वारा एकपदीभवनं तत् वाक्यं न अवगतं. तत् श्लोकस्य वा? न महोदय, बुलेट् लिस्ट् मध्ये स्लैड् मध्ये कुत्र आसीत्? अहं चिन्तयामि लास्ट् अहं पृच्छामि, परन्तु अधुना एव कुत्र अन्तिम स्लैड् वा दर्शयतु. किन्तु सन्धि एकनिमिषं. समस्तपदम् अस्ति चेत् इति आगच्छति, तदुपरि सन्धि अस्ति चेत् इति आगच्छति, तत् वाक्यं कुत्र? अत्र वा? न न महोदय, एतदपि न. एतदेव सन्धिः क्रियते चेत् एकपदी भवनं न. हा तत्र किम् इत्युक्ते वयं दृष्टवन्तः किल पितुराज्ञा इत्यत्र, तत्र एकपदी भवनं न भवति, समासः न भवति इत्यर्थः. पितुः आज्ञा, तत्र पूर्वपदं यदस्ति तत्र प्रातिपदिकं नास्ति किल, परन्तु सर्वशः एकपदः एव अस्ति खलु. सर्वशर्वः सर्वः शर्वः आम् सन्धिः अस्ति तत्र. तदेव
तदेकवाक्य एकपदमेव तत्र समासः कुत्र अस्ति समासः नास्ति परन्तु एकपदमेव अस्ति न महोदय न महोदय द्वेपदे एकपदे द्वेपदे स्तः सर्वः सर्वः द्वेपदे स्तः एकपदी भवनम् इत्युक्ते समासः इत्यर्थः एकपदी भवनं समासः समसनं समासः अनेकस्य पदस्य एकपदी भवनं समासः तत्र मध्ये स्पेस् नास्ति चेत् अपि तत्र पदद्वयम् अस्ति ओ एवं वा अहं चिन्तयामि स्पेस् नास्ति अतः अन्यः स्पेस् नास्ति चेत् तद् संहिता तत्र संहिता इत्युक्ते काम्बिनेशन् अथवा अत्यन्तसामीप्यम् सामीप्यं वर्णानाम् अतिशयिता सन्निधिः संहिता तत्र पाणिनीयसूत्रमपि एकमस्ति परस्सन्निकर्षः संहिता इत्युक्ते अत्यन्तसामीप्यम् तदेव महोदय यत्र बुलेट्स् सन्ति चेत् उदाहरणानि दत्तानि चेत् एवं वा अस्तु अस्तु अहं योजयित्वा एतत् शेर् करोमि धन्यवादः महोदय धन्यवादः महोदय अस्तु इदानीम् अन्यत् उदाहरणमपि पश्यामः वा गृहगतः इत्यस्ति चेत् तत्र तस्य अहम् अत्र टङ्कनं न कृतवती केवलम् अभ्यासार्थं पृच्छामि वदन्तु गृहगतः तत्र विग्रहवाक्यं शारदा महोदयाः अवसरः शारदा महोदय सा नास्ति इति मन्ये शारदा महोदये वदति वदतु महोदय गृह तत्र पूर्वपदमस्ति गृह इति गृह गृहगतं यः सः गृहगतः अग्रे नख भिन्नः नख भिन्नः सुकन्या महोदय नख भिन्नः नखैः भिन्नः नखैः भिन्नः सम्यक् अहं चिन्तयामि नख नखमेव भिन्नः तदपि अस्माकं सर्वेषां न तत्र इत्युक्ते आल् आफ् अस् हेव् सर्टन् टैप् आफ् नेम्स् बट् नरसिंह हि इस् डिफरेण्ट् नखैः नखैः अत्र यदि भिन्नः इति शब्दस्य स्पष्टीकरणं कृतं तदा भेदयति इति अपि भवति वा भित्तः भेद भिन्न भित्तः भेदयति इति ना तत्र हि इज डिफरेंट भिन्न इति भिन्न इति भिन्न इति शब्द भिन्न इति शब्दस्य योजना यदि भवति अव्यय अव्ययम् इति योजयित्वा भवति इति ओके
यदि क्रियापदमस्ति भिन्न कबूधावि कर्मणि भूतकालवाचक दत्तस्वदि तव तु प्रत्यय यदा भवति विद विद इति शब्दस्य विद इति विद इति धातु तस्य भिन्न वित्त या भिन्न यदि भवति तदा अर्थस्य परिवर्तनं भवति भिन्न इति शब्द तदा हिरण्यकश्यपु भवति इति अहं मन्ये अस्तु अग्रे अन्यदेकम् उदाहरणं हरिहरौ इति अस्ति तत्र शंकरी महोदय हरि च हर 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 हरि च हर च हरि च हर च तदनन्तरं प्राचार्यः तत्र प्राचार्यः विठ्ठल महोदय प्राचार्यः प्रगतः आचार्यः प्रगतः आचार्यः अर्थः कः एजुकेटेड् एक्स्ट्रा एजुकेटेड् प्रगतः प्रगतः आचार्यः अग्रे गतः प्रगतः इति अग्रे गतः तद् भवन्तः एव अन्वेष्य मां वदन्ति तत्र प्राचार्यः तस्य अन्यदपि एकः अर्थः अस्ति इत्युक्ते प्राचार्यः इत्युक्ते आचार्य हु इस् नो मोर् इत्यपि एकम् अर्थम् अस्ति अतः तत् अन्वेष्य भवन्तः एव वदन्तु महोदय यदि अहं वदामि आचार्याणां प्रमुखः इत्यपि भवति इत्यपि भवति तद् अन्विष्य सम्यक् अन्विष्य एव वदन्तु कुम्भकारः तत्र शरद् महोदय कुम्भं करोति इति हा कुम्भं करोति इति कुम्भकारः स्वर्गपतितः उषा पाटील महोदय स्वर्गात् पतितः वयं सर्वे स्वर्गात् पतितः एव किमर्थं मम आचार्या वदति वयं सर्वे योगभ्रष्टाः इति यथा भगवद्गीतायाम् उक्तं तथा किमर्थम् इत्युक्ते वयं सर्वं पठामः भगवद्गीतां पठामः उपनिषत् अपि पठामः सर्वं जानीमः किन्तु तद् यत् तत्र वाट् वि नीड् इस् दट् डिटाच्मेण्ट् तद् नास्ति अस्माकं समीपे इति अतः वयं सर्वे स्वर्गात् पतिताः एव अस्तु वेदपण्डितः इत्यत्र पटेल् अभवत् वा पितृसमः पितुः पितुः इत्युक्ते तदनन्तरम् आचारनिपुणः दिलीप् महोदय आचार्ये निपुणः
तत्र आचारेण इति वक्तव्यम्. आचारेण आचारेण सप्तमी पुनः आचार्य इति न भवति. निपुणः इति सप्तमी खलु. तदेव आचार्येषु निपुणः. महोदय तादृशं वेदपण्डितः अपि वेदेषु पण्डितः वेदानां पण्डितः न भवति वा? वेदानां न यत्र कुत्रापि एक्स्पर्टैज् इति वदामः किल तत्र सप्तमी. आचरणेन इत्यपि वक्तुं शक्यते. आचरणमेव आचारः. तस्मिन् निपुणः आचारनिपुणः. तदनन्तरं दीर्घरज्जुः इत्यत्र दीर्घारज्जुः. दीर्घरज्जुः. तदनन्तरं स्थूलपुरुषः दीप्तिमहोदय अस्ति वा? दीप्तिमहोदय न दृश्यते. स्थूलपुरुषः. तदनन्तरं अन्यदेकम् उदाहरणम् इत्युक्ते नरव्याघ्रः तत्र हर्षदा महोदय. नरे व्याघ्रः न नरः व्याघ्रः इव नरव्याघ्रः. अयोध्यानगरी तत्र अयोध्या इति नगरी. दशरथराजः तत्र हेमा महोदय. दशरथ अपि समासं कर्तुं शक्यते. दशसु दिक्षु अप्रतिहतः रथः यस्य सः दशरथः. दशरथः एव राजा दशरथराज. दशरथः इति इति. तदनन्तरं गुरुदेवः माधुरी महोदय. वदामि सारि. गुरुः एव देवः. गुरुः देवः इव नास्ति. इव इति नास्ति. एव गुरुः एव तपः एव इति वदामः तदा. विद्या एव धनं. विद्याधनम् इति. अस्तु अग्रे वेदसम्पत् तत्र मनीषा महोदय. वेदेषु सम्पन्नः न वेदसम्पत् इत्यस्ति. तत्रापि वेदः एव यदि इव इति शब्दस्य प्रयोगः कृतः योग्यं न वा? न तत्र किमर्थमिति अग्रे पश्यामः. विद्यारत्नं तत्र क्षम्यतां महोदय.
वेद संपत् इति शब्दस्य किं विग्रहः किं वे तत्र वेदः एव संपत् इति संपत्ति संपत् संपत् वेद एव संपत् वेदः एव संपत् संपत् स्त्रीलिंग शब्दः अस्ति महोदय संपदा इति भवति संपदा इति न संपत् इत्येव वेदः एव संपत् वेद संपत् तत्र उत्तरपदस्य प्रातिपदिकं भवति वा दट इज शोइंग द इक्विवेलेंट वेदः एव संपत् वेद संपदा संपदा इति न अत्र वेद संपत् इति एकं समस्त पदं दत्तम् एकं समास पदं दत्तम् अस्ति तस्य विग्रह वाक्यं इक्विवेलेंट इट इज शोइंग इक्विवेलेंट डिग्री ना इक्विवेलेंट नास्ति वेदः एव संपत् अन्यत् सर्वं संपत् नास्ति इति अर्थः तदेव तदेव संपत् स्त्रीलिंगे स्त्रीलिंगे अग्रे छायातरुः तत्र सुकन्या महोदय शारदा महोदयायाः अवसरः खलु न वा मम अहमस्मि वदतु महोदय प्रश्नः किं छायातरुः छायातरुः तत्र तरुः छाया न तथा नास्ति किं छाया प्रधानः तरुः छाया प्रधानः इत्युक्ते बहु बहु छाया ददाति तरुः इति अर्थः विग्रहवाक्यं छाया प्रधानः तरुः प्रधानः छाया प्रधानः कुतः आगच्छति तत्र एकः विषयः अस्ति मध्यमपदलोपसमासः इति तस्य मध्यमपदस्य लोपः मध्यमपदलोपसमासः शेड गिविंग ट्री अधिकछायां ददाति अधिकछायाम् अस्ति तस्य छाया प्रधानः तत्र प्रधानः कः छाया प्रधाना का इत्युक्ते छाया इति वक्तुं शक्नुमः छाया प्रधानः वृक्षः वृक्षः तदनन्तरं विन्ध्यगिरिः तत्र कन्या महोदय विन्ध्यगिरिः गिरिः इति पर्वतः अतः जातिः खलु विन्ध्यः इति गिरिः वा तत्र विन्ध्या नाम गिरिः तत्र मध्यमपदस्य लोपः अयोध्यानगरी इत्युक्ते तस्य भिन्नः इत्युक्ते तत्र अयोध्या तत्र सम्भावना पूर्वपदः तत्सर्वम् अग्रे पठिष्यामः अहं केवलं दर्शयितुं कथं भिन्नभिन्नप्रयोगाः भवन्ति तस्य समासस्य वैविध्यता कथम् अस्ति तद् दर्शयितुमेव अहम् एतत् सर्वं वदामि घनश्यामः विट्टल् महोदय घनश्यामः श्यामः एव घनः घन इव घनः
घनः इव इत्युक्ते घनः इत्युक्ते डेन्स इंटेंस महोदय मेघ मेघ घन इत्युक्ते मेघ मेघ घनः मेघ घनः इव श्याम श्यामः इत्युक्ते घनः घनः शब्दस्य अर्थः ब्लैक डार्क डार्क श्यामवर्ण श्यामवर्ण दर्शयति डार्क लाइक अ क्लाउड हेवी इत्यपि घनीभवनम् इत्युक्ते हेवी बिकमिंग हेवी मेघस्य घनीभवनम् अस्ति तत्र श्यामवर्णः त्रिभुवनं तत्र त्रिभुवनं शैलजा महोदय त्रयाणां भुवनानां समाहारः त्रयाणां भुवनानां समाहारः तदनन्तरं त्रिवेदी इति उत्तरभारते बहवः बहूनां नाम त्रिवेदी इति भवति किल चतुर्वेदी त्रिवेदी द्विवेदी तत्र शरद् महोदय त्रिवेदीषु अत्र कोऽपि अस्ति वा द्विवेदी त्रिवेदी चतुर्वेदी नास्ति न जानामि अस्तु त्रिवेदी इति त्रयाणां वेदं त्रयः वेदाः जानन् तत्र विग्रहवाक्यः न भविष्यति अधीतः त्रयाणां वेदानां समाहारः इति भवति समाहारः इत्युक्ते तत्सर्वम् अग्रे समाहारः इत्युक्ते किं तेषां समूहः समूहः एकत्र एकत्र एव समीकृतः अथवा अभ्यस्तः तत्सर्वं भिन्न अर्थाः भवन्ति तत्र तदनन्तरं शैलोन्नतः तत्र उषा महोदय शैल पर्वतेन इव उन्नतः उन्नतः शैल वदतु एकवारं वदतु शैलपर्वतेन इव उन्नतः पर्वतेन इव नास्ति तत्र पर्वतशब्दमेव नास्ति शैलः इव शैलः इव शैलः इव उन्नतः पुरुषः वृक्षः एव शैलः इव उन्नतः शैलेषु उन्नतः न न शैलः इव उन्नतः इत्युक्ते टाल् टाल् लैक् मौण्टन् तदानीम् उन्नतः सप्तमी भवति वा शैलेषु उन्नतः तदन्यत् अत्र शैलोन्नतः इत्युक्ते लैक् टाल् लैक् मौण्टन् अपरं विग्रहं चिन्तयामि शैलेषु उन्नतः इति हिमालयः अपि भवति तद् कथं वदामः तत्र शैल इति पर्वतः तस्य समस्तपदं शैल पर्वतस्य नाम अस्ति एकः पर्वतः अस्ति न पर्वतानां समूहः नास्ति समूहः नास्ति शैल नाम पर्वत इति जानामि किन्तु शैल इति अपि पर्वतस्य अपरं संज्ञा अस्ति अस्तु अन्यदेकम् उदाहरणं पश्यामः शक्यते मुनिशार्दूलः तत्र मुनिः शार्दूलः तत्र कम्पेरिसन् अस्ति एवं विविधरीत्या समासस्य तत्र भेदाः भेदान् द्रष्टुं शक्नुमः
तत्सर्वम् अग्रे पठिष्यामः. अवगतं वा? इदानीं समापयामः इति चिन्तयामि. प्रश्नाः सन्ति चेत् वाट्सप् मध्ये प्रेषयन्तु अथवा अभ्यासवर्गे पृच्छन्तु. अस्तु, ओम् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम् शान्ति शान्ति शान्तिः. हरिः ओम्. श्रीगुरु. अस्तु, धन्यवादः.